ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं हवै मङ्गलम्। ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्व
सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो उवज्झायाणम् नमो लोयसवसाहूणम् एषो पञ्चनमोक्कारो सव्वपावपणासनो मङ्गलाणं च सव्वेसिं पढमं ह वै मङ्गलम्।